पूर्वपक्षे सुत्या सुत्या पूर्वपक्षे पूर्वपक्षे सुत्या सगो सगो सुत्या पूर्वपक्षे पूर्वपक्षे सुत्यासं पूर्वपक्ष इति पूर्वपक्षे सुत्या सगो सगो सुत्या सुत्या संपद्यते पद्यते सगो सुत्या सुत्या संपद्यते संपद्यते पद्यते सगो संपद्यते पूर्वपक्षं पूर्वपक्षं पद्यते सगो संपद्यते पूर्वपक्षं पद्यते पूर्वपक्षं पूर्वपक्षं पद्यते पद्यते पूर्वपक्षं मासा मासा पूर्वपक्षं पद्यते पद्यते पूर्वपक्षं मासा पूर्वपक्षं मासा मासा पूर्वपक्षं पूर्वपक्षं मासा अभ्यभिमासा पूर्वपक्षं पूर्वपक्षं मासा अभि पूर्वपक्षमिति पूर्वपक्षं मासा अभ्यभिमासा मासा अभिसगोसमभिमासा मासा अभिसम् अभिसगोसमभ्यभिसम्पद्यन्ते पद्यन्ते समभ्यभिसम्पद्यन्ते संपद्यन्ते पद्यन्ते सगो संपद्यन्ते ते ते पद्यन्ते सगो संपद्यन्ते ते पद्यन्ते ते ते पद्यन्ते पद्यन्ते ते पूर्वपक्षे पूर्वपक्षे ते पद्यन्ते पद्यन्ते ते पूर्वपक्षे ते पूर्वपक्षे पूर्वपक्षे ते ते पूर्वपक्ष उदुत्पूर्वपक्षे ते ते पूर्वपक्ष पूर्वपक्ष उदुत्पूर्वपक्षे पूर्वपक्ष उत्तिष्ठन्ति तिष्ठन्त्युत्पूर्वपक्षे पूर्वपक्ष उत्तिष्ठन्ति पूर्वपक्ष इति पूर्वपक्षे उत्तिष्ठन्ति तिष्ठन्त्युदुत्तिष्ठन्ति तागुस्तागुस्तिष्ठन्त्युदुत्तिष्ठन्ति तान् तिष्ठन्ति तागुस्तागुस्तिष्ठन्ति तिष्ठन्ति तानुत्तिष्ठत उत्तिष्ठतस्तागुस्तिष्ठन्ति तिष्ठन्ति तानुत्तिष्ठत तानुत्तिष्ठत उत्तिष्ठतस्तागुस्तानुत्तिष्ठत ओषधय ओषधय उत्तिष्ठतस्तागुस्तानुत्तिष्ठत ओषधयः उत्तिष्ठत ओषधय ओषधय उत्तिष्ठत उत्तिष्ठत ओषधयो वनस्पतयो वनस्पतय ओषधय उत्तिष्ठत उत्तिष्ठत ओषधयो वनस्पतयः उत्तिष्ठत इत्युत्तिष्ठतः ओषधयो वनस्पतयो वनस्पतय ओषधय ओषधयो वनस्पतयोन्वनु वनस्पतय ओषधय ओषधयो वनस्पतयो नो वनस्पतयोन्वनु वनस्पतयो वनस्पतयो नुनूदनु वनस्पतयो वनस्पतयो नूत् अनोदन्वनोत्तिष्ठन्ति तिष्ठन्त्युदन्वनोत्तिष्ठन्ति उत्तिष्ठन्ति तिष्ठन्त्युदुत्तिष्ठन्ति तागुस्तागुस्तिष्ठन्त्युदुत्तिष्ठन्ति तान् तिष्ठन्ति तागुस्तागुस्तिष्ठन्ति तिष्ठन्ति तान् कल्याणी कल्याणी तागुस्तिष्ठन्ति तिष्ठन्ति तान् कल्याणी तान् कल्याणी कल्याणी तागुस्तान् कल्याणी कीर्तिः कीर्तिः कल्याणी तागुस्तान् कल्याणी कीर्तिः कल्याणी कीर्तिः कीर्तिः कल्याणी कल्याणी कीर्तिरन्वनु कीर्तिः कल्याणी कल्याणी कीर्तिरनु कीर्तिरन्वनु कीर्तिः कीर्तिरनोदुदनु कीर्तिः कीर्तिरनोद अनोदुदन्वनोत्तिष्ठति तिष्ठत्युदन्वनोत्तिष्ठति उत्तिष्ठति तिष्ठत्युदुत्तिष्ठत्यरात्सुस्तिष्ठत्युदुत्तिष्ठत्यरात्सुः तिष्ठत्यरात्सुररात्सुस्तिष्ठति तिष्ठत्यरात्सुरिम इमे रात्सुस्तिष्ठति तिष्ठत्यरात्सुरिमे अरात्सुरिम इमे रात्सुररात्सुरिमे यजमाना यजमाना इमे रात्सुररात्सुरिमे यजमानाः इमे यजमाना यजमाना इमे यजमाना इति इमे यजमाना इति यजमाना इति यजमाना यजमाना इति तत्तदिति यजमाना यजमाना इति तत् इति तत्तदिति तदन्वनु तदिति तदनु तदन्वनु तत्तदनु सर्वे सर्वे नु तत्तदनु सर्वे अनुसर्वे सर्वेन्वनु सर्वेरात्नुवन्ति रात्नुवन्ति सर्वेन्वनु सर्वेरात्नुवन्ति
सर्वे राध्नुवन्ति राध्नुवन्ति सर्वे सर्वे राध्नुवन्ति राध्नुवन्तीति राध्नुवन्ति श्रियमेवावरुन्धि शीते वाते पुनन्निवेत्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्।